अम्बुधाली ललितोरसि कैटभारेः धाराधरे स्मृत्या तटिदङ्गनी वामातु समस्त जगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गव नन्दनायाः प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजे मधुमाते मन्मथे नामय्यापते तदिह मन्थरमीक्षणार्धम् इन्दीवरोदर मन्थरमीक्षणार्धम् अन्दालसंचमकरालय कन्यकायाः दद्याद्दयानुपौनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्मघर्ममपनीय चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाः इष्टाविशिष्टमतयोऽपि यया दयाद्दा दृष्टा त्रिविष्टपदं सुलभं लभन्ते दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं गृहीष्ट मम पुष्करविष्टरायाः गीर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखर वल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुणैः शुद्ध्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रक्त्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै।